ಎಲ್ಲ ನನ್ನ ನೆಚ್ಚಿನ ಕನ್ನಡಿಗರಿಗೆ ನಮಸ್ಕಾರಗಳು ಹೆಸರು ಸವಿತಾ ಸಿದ್ದೇಶ್ ಶಿಕಾರಿಪುರ ಈ ದಿನದ ಶ್ಲೋಕಗಳನ್ನು ಪ್ರಾರಂಭ ಮಾಡ್ತಾ ಇದ್ದೇನೆ ಗಂಗೆ ಸರಸ್ವತಿ ಸಿಂಧು ಕಾವೇರಿ ಸನ್ನಿಧಿ ಸರಸ್ವತಿ ಕಾಮರೂಪಿಣಿ विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव ेव सर्वं मम देवा, देवा। रामं स्कन्दं हनुमन्तं वैनतेयं मृकोदरं शयनेषु स्मरे नित्यं दुःस्वप्नं तस्य नश्यते रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायै पतये नमः पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनुवे